बहवः उपकृताः भविष्यन्ति एव। सम्पूर्णं सत्रे एतदित्युक्ते प्रायः 60 प्रश्नानेव अत्र चर्चां कुर्मः, येन बहुनां लाभान्विताः भविष्यन्ति एव। तर्हि प्रथमः प्रश्नः अस्ति राष्ट्रीयसंस्कृतसंस्थानं। वास्तविकरूपेण यतोहि एतत् एषः प्रश्नः 2018 तमवर्षे आसीत्, अतः तस्मिन् समये राष्ट्रीयसंस्कृतसंस्थानम् आसीत्, किन्तु इदानीम् एतस्य नाम परिवर्तनं जातम्। इदानीं केन्द्रीयसंस्कृतविश्वविद्यालयः नवदेहली सेण्ट्रल् संस्कृत यूनिवर्सिटी न्यू दिल्ली नाम्ना प्रसिद्धः अस्ति। एतत् कदा परिवर्तनम् अभवत् इति कदाचित् प्रश्नः भविष्यति, अत्र भवन्तः उत्तरं लेखितुम् अर्हन्ति। केन्द्रीयसंस्कृतविश्वविद्यालयः नवदेहली अथवा सेण्ट्रल् संस्कृत यूनिवर्सिटी 2020 तमवर्षे एप्रिल् मासे परिवर्तनम् अभवत् इति। किन्तु राष्ट्रीयसंस्कृतसंस्थानस्य निर्माणं कदा भवति, एतदपि कदाचित् प्रश्नः अपि आगन्तुम् अर्हति। यतः राष्ट्रीयसंस्कृतसंस्थानस्य निर्माणं भवति 1970 तमवर्षे। 1970 तमवर्षे 7+9 तमवर्षे एव राष्ट्रीयसंस्कृतसंस्थानस्य एव निर्माणं भवति एव। कदाचित् एवमपि प्रश्नः भवितुम् अर्हति, एतस्य मूलरूपेण किमुच्यते, ध्येयवाक्यं किम् अस्ति इति। यदा एतस्य ध्येयवाक्यं भवति योनुचान संवहानः इति। सम्पूर्णं लेखितुम् अत्र स्थानं तथा न लभ्यते, तथापि भवन्तः स्मरणे स्थापयन्तु, यनुचानः सुमहानः इति एतस्य ध्येयवाक्यं वर्तते। कदाचित् प्रश्नः भवति, किञ्चित् नागच्छति, तथापि एतस्य परिसराणां संख्या कति अस्ति इत्यादिपि प्रश्नाः भवितुम् अर्हन्ति एव। अतः किञ्चित् स्मरणे स्थापयन्तु, राष्ट्रीयसंस्कृतसंस्थानस्य नूतननाम किम् अस्ति, केन्द्रीयसंस्कृतविश्वविद्यालयः। इतः पूर्वम् एषा संस्था मानितविश्वविद्यालयरूपेण आसीत् एव। परवर्ती प्रश्नं प्रति गच्छामः। ओडिशाराज्ये षष्ठश्रेणीतः संस्कृतशिक्षा प्रचलनस्य वर्षम्। ओडिशाराज्ये षष्ठश्रेणीतः संस्कृतशिक्षा प्रचलनस्य वर्षम्। उत्कलप्रदेशे कदारभ्य संस्कृतशिक्षायाः आरम्भः भवति इति। 2007, 2009, 2008, 2010। वदामः अत्र सम्यक् विकल्पः किं भवति इति। अत्र पश्यामः चेत् अत्र सम्यक् विकल्पः किं भवति, उत्कलप्रदेशे वास्तविकरूपेण 2010 तमवर्षे एव किं भवति, संस्कृतशिक्षायाः आरम्भः भवति। एतस्य प्रभावः कुतः आगच्छति इत्युक्ते, एतस्य मूलप्रभावः आगच्छति प्रारम्भिकरूपेण त्रिभाषासूत्रं चालनीयम् इति यद्यपि नियमः आसीत्, तथापि उत्कलसर्वकारः न पालयति। किन्तु यदा NCF नेशनल् करिकुलम् फ्रेम्वर्क् यदा आगच्छति 2005 तमवर्षे, तदारभ्य किं भवति, ओडिशासर्वकारः एव चिन्तयति यद् एतस्य संस्कृतशिक्षाम् अनिवार्यं कर्तुम्। अनन्तरम् आगच्छति पुनश्च RT 2010 इत्युक्ते रैट् टु एजुकेशन्, तत्रापि लिखितमासीत् त्रिभाषासूत्रं भवितव्यम् इति। अनन्तरमेव षष्ठीकक्षातः एव इत्युक्ते 2010 तः एव आरम्भः भवति। अनन्तरं तदनन्तरं 2011 तमवर्षे सप्तमीकक्षातः संस्कृतशिक्षा आरम्भः भवति। पुनश्च अग्रे अपि 2012 तमवर्षे, एतदपि किञ्चित् स्मरणे स्थापयन्, 2012 तमवर्षे अपि महत्त्वपूर्णं भवति। अस्माकं यद् श्रीजगन्नाथसंस्कृतविश्वविद्यालयः अस्ति, तत्र शिक्षाशास्त्रविभागस्य आरम्भः भवति 2010 तमवर्षे। एतदपि स्मरणे स्थापयन्तु। 2013 अपि कश्चन अत्यन्त उपयुक्तः इत्युक्ते कालः अस्ति। 2013 तमवर्षे किं भवति, सिटी कोर्स् मध्ये अस्माकं संस्कृतस्य प्रवेशः भवति। केचन मुख्यांशाः, NCF कदा आगतं, NCF 2005, RTE रैट् टु एजुकेशन् 2010 स्मरणे स्थापयन्तु। तस्मिन् वर्षे एव षष्ठीकक्षातः संस्कृतशिक्षा उत्कलप्रदेशे आरम्भः भवति। 2011 तमवर्षे सप्तमीकक्षातः भवति। 2012 तमवर्षे श्रीजगन्नाथसंस्कृतविश्वविद्यालये शिक्षाशास्त्रविभागस्य प्रारम्भः। 2013 तमवर्षे माध्यमिकशिक्षापरिषद् इत्युक्ते सिटी विभागे संस्कृतशिक्षा आरम्भः भवति। अग्रे गच्छामः परवर्ती प्रश्नं प्रति। परवर्ती प्रश्नः अस्ति, श्रीजगन्नाथसंस्कृतविश्वविद्यालये शिक्षाशास्त्रविभागस्य शुभारम्भः वर्षम्। शिक्षाशास्त्रविभागः कस्मिन् वर्षे श्रीजगन्नाथसंस्कृतविश्वविद्यालये आरम्भः भवति इति एकः प्रश्नः भवितुम् अर्हति। कदाचिदपि प्रश्नः आगमिष्यति, श्रीजगन्नाथसंस्कृतविश्वविद्यालये कदा आरम्भः अभवत् इति। तदा सम्यक् विकल्पः किं भवति, 1981। एतत् स्मरणे स्थापयन्तु। 1981 हेरापञ्चमी तद्दिवसे आसीत्। तदानीन्तन उत्कलस्य मुख्यमन्त्री आसीत् जानकीवल्लभपट्टनायक् महोदय। तस्य करकमलेन एव किं अभवत् एव, श्रीजगन्नाथसंस्कृतविश्वविद्यालयस्य स्थापना अभवत् एव। कदाचित् एतादृशप्रसङ्गेषु अपि प्रश्नः भवितुम् अर्हति एव। अस्तु, एकवारं तत्र पश्यन्तु। पुनश्च अत्र अस्ति, एतस्य उत्तरं तु मया पूर्वमेव उक्तमेव। श्रीजगन्नाथसंस्कृतविश्वविद्यालये कदा शिक्षाशास्त्रविभागस्य आरम्भः भवति इत्युक्ते अत्र 2012 तमवर्षे एव श्रीजगन्नाथसंस्कृतविश्वविद्यालये शिक्षाशास्त्रविभागस्य आरम्भः भवति एव। अन्ये केचन अंशाः, यथा 2010 तमवर्षे षष्ठीकक्षा, 2011 तमवर्षे सप्तमीकक्षा, एवं प्रकारेण अपि अत्र भवति। अस्तु, अग्रे पश्यामः। एतत् स्मरणे स्थापयन्तु। हेरापञ्चमी तिथि 1981 श्रीजगन्नाथसंस्कृतविश्वविद्यालयस्य स्थापना दिवसः इति। अस्तु, परवर्ती प्रश्नं प्रति गच्छामः। परवर्ती प्रश्नः अस्ति, भारतस्य प्रतिष्ठे द्वे इति वाक्यं केन उक्तं। भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृति तथा इति पूर्णं तत्र वाक्यमस्ति। तर्हि भारतस्य प्रतिष्ठे द्वे एतद् वाक्यं कस्य उक्तिः अस्ति, अथवा एतत् कस्य उक्तिः वर्तते, एषा उक्तिः कस्य भवति। चत्वारः विकल्पाः सन्ति, विल्सन् जोन्स्, विल्सन्स्, जार्ज् फास्टन् अथवा मोनियर् विलियम्स्।
वदामः अत्र सम्यक् विकल्पः किं भवति इति। वयं तु जानीमः एतत् एतादृशप्रश्नानां तु वयम् इतः पूर्वं बहुवारं चर्चां कृतवन्तः। अतः सम्यक् अत्र विकल्पः किं भवति, एच्.एस्. विल्सन् महोदय। पूर्णं किञ्चित् स्मरणे स्थापनीयं भवति। एच्.एस्. विल्सन् महोदय एतस्य किम् आसीत् एव, भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृतिः तथा इति वाक्यमेव उक्तवान् एव। अत्र सम्यक् विकल्पः किम् अस्ति, विल्सन् महोदय, एच्.एस्. इति नास्ति, विल्सन् महोदय एव एतत् उक्तवान् एव। इतोपि केचन अंशाः सन्ति यान् किञ्चित् वयं किं करणीयं, स्मरणे स्थापनीयं भवति। यथा केचन वैदेशिकाः सन्ति, तेषां किं किम् अभवत् तदपि किञ्चित् लेखनीयं भवति। अस्तु, कदाचित् आगच्छति एव अन्येषां विषये चेत् तद् अग्रे चर्चां कुर्मः एव। अस्तु, परवर्ती अस्ति पञ्चचत्वारिंशत् प्रश्नः अस्ति। सप्त 85-सप्तदशतमे मिते वर्षे गीतया आङ्ग्ल अनुवादं केन कृतं, माक्स् मुलर्, चार्ल्स् विल्किन्स्, मक्डोनाल्ड् एवं कीत्। वदामः अत्र सम्यक् विकल्पः किं भवति, 1785 मिते वर्षे गीतायाः, श्रीमद्भगवद्गीतायाः आङ्ग्ल अनुवादं केन कृतम् इति। अत्र सम्यक् विकल्पः किं भवति, चार्ल्स् विल्किन्स् महोदयः श्रीमद्भगवद्गीतायाः आङ्ग्लभाषया अनुवादं करोति। अन्ये ये सन्ति यथा माक्स् मुलर् तु भवति अस्माकं किं, ऋग्वेदस्य अनुवादकः अस्ति। ऋग्वेदस्य सायणभाषस्य अनुवादकः भवति कः, माक्स् मुलर् महोदय। कदा इति कदाचित् प्रश्नः आगच्छति, तस्मिन् समये उत्तरं वयं वक्तुं शक्नुमः। 1867 इति वर्षे माक्स् मुलर् ऋग्वेदस्य अनुवादकः भवति। एतत् स्मरणे किञ्चित् स्थापयन्तु एव, ऋग्वेदः इति। तथैव अन्ये अपि केचन सन्ति यथा चार्ल्स् विल्किन्स् महोदयं तु वयं ज्ञातवन्तः एव, श्रीमद्भगवद्गीतायाः आङ्ग्लानुवादकः, पुनश्च हितोपदेशस्य अपि एषः आङ्ग्लानुवादकः भवति। द्वयमस्ति, गीता, केवलं गीता इति न, गीतया सह किं, हितोपदेशः। हितोपदेशस्य रचनाकारः तु वयं जानीमः कः अस्ति इति, हितोपदेशः पुनश्च श्रीमद्भगवद्गीता, एतयोः रचनाकारः भवति अस्माकं चार्ल्स् विल्किन्स् महोदयः। तथैव अन्य एकः अस्ति मक्डोनाल्ड् इति, सः किमस्ति, प्राक्टिकल संस्कृत डिक्शनरी इति, एतत् स्मरणे स्थापयन्तु। मक्डोनाल्ड् महोदयस्य कृते किं भवति, प्राक्टिकल संस्कृत डिक्शनरी इति, एतस्य रचनाकारः भवति मक्डोनाल्ड् महोदय। तत् किञ्चित् स्मरणे स्थापयन्ति, प्राक्टिकल। अस्तु, अग्रे पश्यामः परवर्ती प्रश्नं प्रति। वेदस्य मुखं किम् इति उच्यते, वेदस्य मुखं किम् अस्ति। चत्वारि विकल्पाः सन्ति, छन्दः, ज्योतिषं, निरुक्तं, व्याकरणं। न जानीमः एव वयं, वेदस्य मुखम् अस्ति व्याकरणम् इति। अत्र सम्यक् विकल्पः किं भवति, वेदस्य मुखं व्याकरणम् इति। तथैव अन्ये यथा सन्ति, यथा छन्दः भवति पादः इति। छन्दशास्त्रस्य रचनाकारः भवति कः इति भवन्तः कमेण्ट् बाक्स् मध्ये वदन्तु, छन्दशास्त्रस्य रचनाकारः कः। ज्योतिषम् इति अस्ति, ज्योतिषमध्ये क्षम्यताम् एकं क्षणं, क्षणं। हाँ, ज्योतिषं वास्तविकरूपेण किम् अस्ति, चक्षु भवति। ज्योतिषं भवति चक्षु। तथैव व्याकरणं तु वयं ज्ञातवन्तः, व्याकरणं भवति मुखम् इति। व्याकरणम् अस्माकं मुखं भवति। तथैव अग्रे किमस्ति नाम, निरुक्तं भवति कर्णम् इति तु वयं जानीमः, निरुक्तं भवति कर्णः इति। अतः छन्दः भवति पादः, ज्योतिषं चक्षु, निरुक्तं कर्णः, व्याकरणं मुखं। तथैव यतोहि वेदाङ्गपुरुषस्य षड् अङ्गानि सन्ति। चतुर्णां विषये तु ज्ञातवती, इतोपि द्वयमस्ति। यथा द्वे के, शिक्षा भवति नासिका, कल्पः भवति हस्तः। एवं प्रकारेण वेदाङ्गपुरुषस्य षड् अङ्गानि सन्ति। एकवारं पुनश्च श्रावयामि। छन्दः भवति पादः, छन्दशास्त्ररचनाकारे आचार्य पिङ्गळः बहु उत्तमं ये उक्तवन्तः। ज्योतिषं भवति चक्षु, निरुक्तं कर्णः, व्याकरणं मुखं, शिक्षा नासिका, पुनश्च अस्ति कल्पः भवति हस्तः इति। अस्तु, परवर्ती प्रश्नं प्रति गच्छामः। 47 प्रश्नः अस्ति, व्यावहारिकव्याकरणस्य परिचयान्तरं किं। व्यावहारिकव्याकरणस्य परिचयान्तरं किं भवति। बहु उत्तमं प्रश्नः अस्ति एव। कदाचित् प्रश्नः अपि परीक्षासु बहुवारमपि आगच्छति एतादृशः प्रश्नः। एतत् गतवर्षे अपि परीक्षासु आसीत् एव। व्यावहारिकव्याकरणस्य परिचयान्तरं किं। प्रक्रियाव्याकरणं, छन्दव्याकरणं, क्षम्यताम् एकं क्षणं, प्रक्रियाव्याकरणं, छन्दव्याकरणं, पारिभाषिकव्याकरणम् अथवा तात्विकव्याकरणम्। अत्र वदामः सम्यक् उत्तरं किं भवति। प्रक्रियाव्याकरणं नाम किं भवति, व्याकरणं किं भवति, व्यावहारिकं व्याकरणम्, एकमस्ति तात्विकव्याकरणं। तत्र वदति किं, व्यावहारिकव्याकरणं किं नाम्ना प्रसिद्धम् इत्युक्ते, व्यावहारिकं व्याकरणं छद्मव्याकरणम् इति उच्यते एव। अपरम् एकं व्याकरणं किमस्ति, तात्विकव्याकरणम् इति। तात्विकव्याकरणम् इति अपरम्, एतस्य आङ्ग्लनाम अपि स्मरणे स्थापयन्तु। अस्तु, यतोहि आङ्ग्लनाम अग्रे अपि चर्चा करणीया भवति, अतः अग्रे आङ्ग्लनामेषु एव नाम्ना विषये चर्चां कुर्मः एव। अस्तु, परवर्ती प्रश्नं प्रति गच्छामः। कार्यकाले समुत्पन्ने एवं विद्या न भवति। कार्यकाले समुत्पन्ने का विद्या न विद्या भवति। कंठस्था, क्षणमेकं, हाँ, कार्यकाले समुत्पन्ने कंठस्था, पुस्तकस्था, गुरुगता अथवा परगता। वदामः अत्र सम्यक् विकल्पः किं भवति। कार्यकाले कीदृशी विद्या
कार्यकाले भवति अस्माकं पुस्तकस्था विद्या। कार्यकाले अस्माकं पुस्तकस्था विद्या। पुस्तकस्था या विद्या परौ हस्ते गतं धनं कार्यकाले समुत्पन्ने काशविद्या किं तद्धनं। किञ्चित् इदानीं किञ्चित् अप्डेट् अभवत् एव। इदानीम् एतत् श्लोकं न चलति, इदानीं किञ्चित् नूतनं श्लोकं चलति। दूरवाणी मध्ये स्थित PDF फैल् पुनश्च फोन्पे द्वारा प्रदत्तं धनं कार्यकाले समुत्पन्ने किं तद् PDF किं तद् फोन्पे द्वारा प्रेषितं धनं। तथैव यदि कथनस्य अभिप्रायः भवति, यदि वयं PDF रूपेण यदि किमपि विषयं यदि मोबाइल मध्ये स्थापयामः अथवा फोन्पे द्वारा यदि कस्मै यदि वयं धनं दद्मः, यदि आवश्यकतासमये तद् यदि पुस्तकं न लभ्यते अथवा PDF न लभ्यते अथवा आवश्यकतासमये यदि फोन्पे द्वारा प्रेषितं धनं न लभ्यते तर्हि तस्य महत्त्वमेव नास्ति इति। अस्तु, परवर्ती प्रश्नं प्रति गच्छामः। सिद्धान्तः प्रथमं प्रदीयते, सिद्धान्तं प्रारम्भिकसमये कुत्र दीयते इति अत्र प्रश्नं करोति एव। आरोहप्रणाल्याम् अत्र आरोहप्रणाल्याम् अवरोहप्रणाली, पाठ्यपुस्तकप्रणाली अथवा भाषासंसर्गप्रणाली। अत्र वदामः सम्यक् विकल्पः किं भवति। प्रारम्भिकसमये सिद्धान्तः, सिद्धान्तः इत्युक्ते नियमः कुत्र दीयते इति अत्र प्रश्नं करोति। प्रारम्भिकसमये नियमस्य आगमनं कुत्र भवति। पश्यामः चेत् अत्र सम्यक् विकल्पः किं भवति। प्रारम्भिकसमये नियमस्य आगमनम् अस्ति अवरोहप्रणाली, वयं सर्वे जानीमः। एक प्रश्न कुत्रचित् आसीत् मया दृष्टम्, अवरोहप्रणाली कति भागेषु विभक्तः इति। अवरोहप्रणाली कति भागेषु विभक्तम् इति ते पश्यामः चेत् अवरोहप्रणाली मुख्यरूपेण 6 भागेषु विभक्तः भवति। इत्युक्ते एतत् सोपान किं भवति। पदच्छेद, पदार्थोक्ति, विग्रहवाक्ययोजना, आक्षेपार्थं समाधानं किमस्ति स्मरामि किञ्चिदेव। एवं प्रकारेण तद् भवति। षड् भवति इति चिन्तयामि। पदच्छेद, पदार्थोक्ति, विग्रह, वाक्ययोजना, आक्षेपार्थ एवं समाधान। एवं प्रकारेण व्याख्यानं षड्विधं। व्याख्यानम् एतत् किं भवति। व्याख्यानं कति भागेषु विभक्तम् इत्युक्ते 6 भागेषु विभक्तं भवति। अस्तु, एतेषां किञ्चित् नाम अपि भवन्तः आङ्ग्लनामानि अपि स्मरणे स्थापयन्तु, यद्यपि एते सर्वे किं बहु आवश्यकता भवन्ति एव। अस्तु, परवर्ती प्रश्नं प्रति गच्छामः। अवरोहप्रणाली मुख्यरूपेण व्याकरणशिक्षणे प्रयोगः भवति। एतदपि स्मरणे स्थापयन्तु। एतस्य प्रयोगः कुत्र भवति इत्युक्ते व्याकरणशिक्षणे। अत्र एषा पद्धतिः अमनोवैज्ञानिक पद्धतिः भवति। एतदपि स्मरणे स्थापयन्तु। अमनोवैज्ञानिक प्रणाली अस्ति। अमनोवैज्ञानिक कारणात् अपि बहवः एते पद्धतिः उपकृता न भवन्ति। शिक्षकाय पाठनाय सरलं भवति, किन्तु छात्राणां कृते बोधनाय कष्टदायकं भवति। अतः एवं प्रकारेण बहवः गुणाः सन्ति, बहवः दोषाः सन्ति। अतः तद्विषये अत्र चर्चां न कुर्मः, अग्रे कदाचित् भविष्यति एव। परवर्ती प्रश्नः अस्ति, हर्वट् प्रणाल्यां सोपानानि कति। हर्वट् प्रणाल्यां कति सोपानानि सन्ति। 3, 4, 5 अथवा 6। पश्यामः चेत् तत्र किं भवति। हर्वट् महोदयस्य यदा गद्यशिक्षणक्षेत्रे तस्य प्रवेशः भवति तस्मिन् समये सोपानानां संख्या अस्ति कति, 5। किञ्चित् स्मरणे स्थापयन्तु। हर्वट् महोदयस्य कति सोपानानि इत्युक्ते 5 सोपानानि। कदाचित् प्रश्नः आगमिष्यति कानि च तानि, तत्र के भवन्ति। प्रारम्भिकसमये स्मरणे स्थापयन्तु। प्रारम्भिकसमये अस्ति प्रस्तुति किञ्चिदेकं, पुनश्च अस्ति उपस्थापना इति। एतत् किञ्चित् भवन्तः लिखित्वा स्थापयन्तु। पुनश्च तुलना, तथैव अस्ति किमेव आत्मीकरणं, पुनश्च अस्ति प्रयोगः। एवं प्रकारेण तद् किं भवति। 6 भागेषु विभक्तं भवति, क्षम्यतां 5 भागेषु विभक्तं। एकं किमस्ति हर्वट् पञ्चपद्धतिमध्ये प्रस्तुति, उपस्थापना, पुनश्च तुलना, पुनश्च आत्मीकरण, प्रयोग। पुनरेकवारं वदामि, स्मरणे स्थापयन्तु। प्रस्तुति, उपस्थापना, तुलना, आत्मीकरण, प्रयोग। एवं प्रकारेण 6 भागेषु विभक्त, क्षम्यतां 5 भागेषु विभक्ताः भवन्ति। ततः पूर्वं मुख्यरूपेण किं गद्यशिक्षकानि एतेषां प्रयोगं भवति। पुनरेकवारं के सन्ति इत्युक्ते एकवारं पुनश्च स्मरणे स्थापयन्तु। प्रारम्भिकसमये प्रस्तुति, उपस्थापना, तुलना, आत्मीकरण, प्रयोग। एवं प्रकारेण 5 भागेषु विभक्ताः सन्ति एव। अनन्तरं किम् अभवत्, एव पञ्चपद्धतीनां प्रयोगं कृत्वा पाठनं बहु कष्टकरम् आसीत्। साक्षेप्यं न भवति स्म, बहु समयं भवति स्म। अतः अनन्तरं 3 सोपानेषु विभाजनं जातम्। एकं किम् आसीत्, उपक्रमः। एतदपि स्मरणे स्थापयन्तु। प्रारम्भिकसमये उपक्रमः, तदनु उपस्थापना इति द्वितीयं सोपानं, उपस्थापना, तृतीयं सोपानं भवति प्रयोगः इति। अतः एवं प्रकारेण 4 भागेषु एतस्य, क्षम्यतां 3 भागेषु विभक्तं भवति। इदानीं कति विभागाः सन्ति इत्युक्ते 3 विभागाः, 3 विभागाः, उपक्रम, उपस्थापना, प्रयोगः इति। अस्तु, परवर्ती प्रश्नं प्रति गच्छामः। उपस्थापना सोपानम् अङ्गः भवति। उपस्थापनां कस्य एकः अङ्गः अस्ति। प्रत्यक्षपद्धतिः, आरोहपद्धतिः, परोक्षपद्धतिः अथवा अन्वयपद्धतिः। वदामः अत्र सम्यक् विकल्पः किं भवति।
पश्यामः चेत् उपस्थापना इति कुत्र आगच्छति, उपस्थापना आगच्छति प्रत्यक्षपद्धतिः। प्रत्यक्षपद्धत्याः अपरं नाम किम् अस्ति, प्रत्यक्षपद्धतेः अपरं नाम अस्ति डैरेक्ट् मेथड्। स्मरणे स्थापयितुं डैरेक्ट् मेथड् इति तस्य आङ्ग्लनाम भवति, कदाचित् प्रश्नः अपि आगमिष्यति। उपक्रमसोपाने किं किं करणीयं, उपक्रमसोपाने आदर्शवाचनं करणीयं, पुनश्च उच्चपठनं कारणीयं, सस्वरपठनं करणीयम्, अतः एवं प्रकारेण बहवः विषयाः अत्र संश्लिष्टाः सन्ति। केवलं गद्यशिक्षादाने एव किं भवति, प्रत्यक्षपद्धतेः एव प्रयोगं भवति। प्रत्यक्षपद्धत्यां कुत्रचित् हर्वटीय पञ्चपद्धतीनां प्रयोगं भवति, कुत्रचित् पद्धतित्रयं तेषां प्रयोगः भवति। यथा त्रीणि च कानि इत्युक्ते ते भवन्ति अस्माकं प्रमुखरूपेण उपक्रमः, उपस्थापना, पुनश्च प्रयोगः। एते त्रयः अत्र सन्ति इत्युक्ते उपक्रमः, पुनश्च उपस्थापना, पुनश्च प्रयोगः इति त्रयेषु भागेषु विभक्तः एव। एतेषां नाम तु ज्ञातवन्तः, प्रत्यक्षपद्धतिः डैरेक्ट् मेथड्, परोक्षपद्धतिः भवति इन्डैरेक्ट् मेथड्, पुनश्च अन्वयपद्धतिः इत्युक्ते अत्र प्रोच् डैरेक्ट् मेथड्, प्रोच् ओर्डर् मेथड् इति भवति। अतः एवं प्रकारेण किं पद्धतयः भवन्ति एव। तेषाम् आङ्ग्लनामानि अपि स्मरणे स्थापयन्तु, क्षम्यताम्। परवर्ती प्रश्नः अस्ति एव 52 इति, संस्कृतभाषायां परोक्षपद्धतिः बाहुल्येन गृह्यते। परोक्षपद्धत्याः प्रयोगः कुत्र भवति इति अत्र प्रश्नं करोति। परोक्षपद्धतिः एतस्य यदि वयं पश्यामः तो परोक्षपद्धति विषये प्रश्नं भवति। संस्कृतभाषायां परोक्षपद्धतिः कुत्र व्यवहारं भवति, गद्ये, क्षम्यतामेकं क्षणं, गद्यभागे, व्याकरणभागे, पद्यभागे, अनुवादभागे। पश्यामः चेत् अत्र सम्यक् विकल्पः किं भवति, अत्र मुख्यरूपेण पश्यामः चेत् अत्र सम्यक् विकल्पः भवति पद्यभागे इति। व्याकरण परोक्षपद्धतिः कुत्र व्यवहारः भवति इत्युक्ते पद्यभागे मुख्यरूपेण अत्र प्रयोगः भवति एव। किञ्चित् तु एतस्य नामानि तु वयं ज्ञातवन्तः एव। प्रत्यक्षपद्धति मध्ये प्रत्यक्षपद्धति गद्यभागे व्यवहारं भवति, एतत् तु जानीमः वयं। गद्यभागे प्रत्यक्ष व्याकरणं पाठनाय इति पश्यामः चेत् व्याकरणपाठनाय के सन्ति, आरोहपद्धतिः अस्ति, अवरोहपद्धतिः अस्ति। एते तु पद्धतिद्वयं मुख्यरूपेण, आरोहो एकम् अस्ति, पुनश्च अवरोहो इति एकं भवति। पद्यभागे यतोहि आगच्छति के अंशः इत्युक्ते पद्यभागे आगच्छति अस्माकं परोक्षपद्धतिः इति। अनन्तरम् अस्ति किं पश्यतु, एतस्य अपरनाम अपि एकं भवति सूत्रपद्धतिः इति। कदाचित् प्रश्नः आगमिष्यति, सूत्रपद्धतिनाम्ना का पद्धतिः प्रसिद्धा, सूत्रपद्धतिनाम परोक्षपद्धतिः प्रसिद्धा भवति। मुख्यरूपेण पश्यामः चेत् अत्र किं किं भवति, ज्ञातात् अज्ञातं प्रति गमनं भवति, एतत् स्मरणे स्थापयन्तु। प्रश्नः कदाचित् भवितुम् अर्हन्ति, ऐसमः प्रश्नः आसीत् अपि, ज्ञातात् अज्ञातं प्रति कस्यां पद्धत्यां गमनं भवति इति। क्षणमेकम्। परोक्षपद्धति विषये यदि इतोपि पश्यामः चेत् परोक्षपद्धतिः किं भवति, परोक्षपद्धतिद्वारा वयं वास्तविकरूपेण छात्राणां वर्णशुद्धि व्याकरणनियमान् यथोचितं धारणा अस्माकं न भवति। अत्र इतोपि यदि पश्यामः चेत् अत्र किं भवति, अतिरिक्तसाहित्यं, नाटक इत्यादि पाठयितुमपि परोक्षपद्धत्याः अपि प्रयोगः भवति एव। अस्तु, इतोपि ज्ञातवन्तः एव वयं किं किं नाम इत्युक्ते व्याकरणपाठनाय मुख्यरूपेण आरोहपद्धतिः, अवरोहपद्धतिः, एते पद्धतयः सन्ति एव। अस्तु, परवर्ती प्रश्नं प्रति गच्छामः। आविष्कारपद्धतिनाम्ना परिचिता, आविष्कारपद्धतिनाम्ना का पद्धतिः परिचिता अस्ति, अवरोहपद्धतिः, आरोहपद्धतिः, अथवा अवरोहपद्धतिः, आरोहपद्धतिः, प्रत्यक्षपद्धतिः अथवा परोक्षपद्धतिः। वदामः अत्र सम्यक् विकल्पः किं भवति, आविष्कारपद्धतिनाम्ना का पद्धतिः परिचिता इति। पश्यामः चेत् तत्र सम्यक् विकल्पः किं भवति, आविष्कारपद्धतिः इत्युक्ते अस्माकम् आरोहपद्धतिः एव किं भवति, आविष्कारपद्धतिनाम्ना एव प्रसिद्धा भवति एव। आविष्कारपद्धतिः अथवा आरोहपद्धतिद्वारा वयम् अस्माकं कः लाभः भवति, तत्र छात्रः आनन्ददायकं भवति। उदाहरणतः अस्माकं गमनं भवति कुत्र, उदाहरणतः सूत्रं प्रति गमनं भवति, अतः नियमं प्रति गमनं भवति। अतः छात्राः अत्र अत्यन्तम् आनन्दम् अनुभवन्ति, मनोवैज्ञानिकपद्धतिः भवति, आकर्षकपद्धतिः भवति, अतः एते सर्वे तस्य गुणाः भवन्ति एव। अतः आविष्कारपद्धतिनाम्ना का पद्धतिः प्रसिद्धा इत्युक्ते आविष्कारपद्धतिनाम्ना आरोहपद्धतिः प्रसिद्धा भवति एव। तस्य गुणः कः इत्युक्ते छात्राणां कृते आनन्ददायकं भवति, छात्राः उपकृताः भवन्ति, पाठने किञ्चित् समयः गच्छति, एषः दुर्गुणः भवति अथवा दोषः भवति, पाठने अधिकसमयः गच्छति इति तस्य दुर्गुणं भवति। कक्षा अपि सर्वदा किं भवति, प्रायः किं भवति, विशृङ्खलितः भवति, यतोहि छात्रकेन्द्रितकक्षा भवति। इतोपि एतेषाम् आङ्ग्लनाम अपि स्मरणे स्थापयन्तु एव। परवर्ती प्रश्नः अस्ति, व्याकरणे अस्माकं व्याख्यानं कतिविधं, व्याकरणव्याख्यानं कतिविधम् इति प्रश्नं करोति। पश्यामः चेत् अत्र सम्यक् विकल्पः किं भवति, व्याकरणे अस्माकं व्याख्यानं षड्विधं भवति। एकं श्लोकमपि पूर्वं मया उपस्थापितम् आसीत्, पदच्छेद, पदार्थोक्ति, विग्रहवाक्ययोजना, आक्षेपार्थसमाधानं, व्याख्यानं षड्विधं। पदच्छेद, कानि कानि तानि षड् इत्युक्ते स्मरणे स्थापयन्तु। पदच्छेद एकं प्रारम्भिकसमये अस्ति, पदच्छेद, पदार्थ उक्ति इति, पुनश्च अस्ति विग्रह, पुनश्च अस्ति वाक्ययोजना, पुनः अस्ति आक्षेपार्थ, पुनश्च अस्ति समाधान।
एवं प्रकारेण किं भवति एते षड्भागेषु विभक्ता भवन्ति एव। व्याख्यानं कुत्र अधिकम् आगच्छति इत्युक्ते अवरोहपद्धत्याम्। एतदपि स्मरणे स्थापयन्तु, कुत्र आगच्छति एतेषां प्रयोगः भवति अवरोहपद्धत्याम् इति। परवर्तीयसमये अस्ति प्रश्नः अस्ति आदौ विशेषणं योज्यं, प्रारम्भिकसमये विशेषणस्य कुत्र योजनीयं भवति इति प्रश्नं करोति एव। कस्यां पद्धत्यां प्रारम्भिकसमये किं भवति न विशेषणं योजनीयं भवति। अत्र सम्यक् विकल्पः किं भवति दण्डान्वयपद्धत्यां। दण्डान्वयपद्धत्यां किं भवति प्रारम्भिकसमये विशेषणस्य योजनं भवति। प्रारम्भिकसमये विशेषणं प्रारम्भे विशेषणं योजयतु, द्वितीये विशेष्यं स्मरणे स्थापयन्तु, तृतीये किम् अस्ति विशेषणं विशेषात् परं क्रियापदानां योजनम् इति तत्र नियमः अस्ति। विशेषणं प्रारम्भिकसमये, परवर्तिसमये विशेष्यम्, अनन्तरं क्रियापदानां क्रियापद इत्युक्ते अत्र अव्ययपदम् इति अपि चिन्तयितुम् अर्हति। यथा त्वा तुमुन् ल्यप् एते सर्वेषां प्रयोगः भवति एव। अनन्तरं त्वा तुमुन् ल्यप् एतेषां पदानां प्रयोगः भवति एव। एतस्य आङ्ग्लो नाम्ना यद् आङ्ग्लो नाम भवति तदपि सर्वं स्मरणे स्थापयन्तु, यतोहि अत्यन्तं महत्त्वपूर्णं भवति। खण्डान्वये यदि वयं पश्यामः चेत् खण्डान्वयपद्धत्याः आङ्ग्लो नाम किम् अस्ति इन्डैरेक्ट् प्रोज् मेथड्। कदाचित् प्रश्नः आगमिष्यति, एतत् स्मरणे स्थापयन्तु। खण्डान्वयपद्धत्या आङ्ग्लो नाम किम् अस्ति न इन्डैरेक्ट् प्रोज् मेथड् इति। दण्डान्वयपद्धत्या आङ्ग्लो नाम किम् अस्ति डैरेक्ट् प्रोज् मेथड् इति। इन्डैरेक्ट् प्रोज् मेथड् किम् इन्डैरेक्ट् प्रोज् मेथड् इत्यस्य आङ्ग्लो नाम संस्कृतनाम भवति दण्डान्वयपद्धतिः। खण्डान्वयपद्धतिः नाम्ना कः प्रसिद्धः, क्षम्यतां, खण्डान्वय पद्धतिः अस्ति इन्डैरेक्ट्। इन्डैरेक्ट् इति कुत्र आगच्छति खण्डान्वय, दण्डान्वय अस्ति डैरेक्ट्। किमर्थमत्र इन्डैरेक्ट् इत्युक्ते खण्डान्वय पद्धत्यां ये प्रश्नाः भवन्ति ते प्रश्नः किं यथा श्लोकस्य अर्थज्ञानार्थं खण्डान्वय पद्धत्यां किं भवति मुख्यरूपेण प्रश्नोत्तररूपेण भवति। एतत् स्मरणे स्थापयन्तु, खण्डान्वय पद्धत्यां प्रश्नोत्तररूपकं भवति, दण्डान्वय पद्धत्यां डैरेक्ट् भवति एव। अस्तु, परवर्ती प्रश्नं प्रति गच्छामः। स्वयंभूव उत्कृष्टा वाक्। प्रश्न अस्ति स्वयंभूवा उत्कृष्टा वाक् नित्या अनित्या कार्यरूपा साधि। वदामः अत्र सम्यक् विकल्पः किं भवति। श्लोकमेकमस्ति तत् वदामि, भवन्तः अपि सम्भवति चेत् लिखन्तु। अत्र प्रयत्नं करोमि लेखनाय। अनादि निधना नित्या वाक्सृष्टा स्वयंभुवा आदौ वेदमयी दिव्या यतः सर्वप्रवृत्तयः। स्मरणे पुनश्च स्थापयन्तु, अथवा किञ्चित् वीडियो पौज् कृत्वा लिखन्तु अपि। अनादि निधनां नित्या वाक्सृष्टा स्वयंभुवा आदौ वेदमयी दिव्या यतः सर्वप्रवृत्तयः। एतद् भवति किम्, अतः तेन व्याजेन किं भवति श्लोकानुसारेण अत्र स्वयंभूव उत्कृष्टा वाक् का सा भवति नित्या। अस्तु, परवर्ती प्रश्नं प्रति गच्छामः। अधिके समयः न स्वीकरोमि, यतोहि प्रायः सरलाः प्रश्नाः सन्ति। संस्कृतभाषायाः प्राचीनं रूपं किं। संस्कृतभाषायाः यत् प्राचीनरूपं कः भवति। लौकिकशब्दः, छन्दः, ग्राम्यं, नकारं। पश्यामः चेत् अत्र सम्यक् विकल्पः भवति संस्कृतभाषायाः प्राचीनरूपं भवति छन्दः इति। परवर्ती प्रश्न अस्ति, पश्यन्तु। भाषापरिवारस्य शतं वर्गमध्ये अन्तर्भुक्तः भवति। भाषापरिवारं तु वयं जानीमः एव। भाषापरिवारस्य शतं वर्गमध्ये कः अन्तर्भुक्तः भवति। जर्मनी भाषा, इङ्ग्राजी भाषा, ग्रीक् भाषा अथवा ईरानी भाषा। वदामः अत्र सम्यक् विकल्पः किं भवति। भाषापरिवारस्य शतं वर्गमध्ये तेषु कस्य आगमनं भवति। जर्मनी, इङ्ग्राजी, ग्रीक् अथवा ईरानी भाषा। पश्यामः चेत् किं भवति। भाषापरिवारस्य विषये यदि वयम् एकम् अहं स्वतन्त्रं वीडियो अपि निर्मितवान्, उपलब्धः अस्ति इण्टर्नेट् मध्ये, तद् द्रष्टुं भवन्तः अर्हन्ति एव। भाषापरिवारस्य शतं वर्गमध्ये कः अन्तर्भुक्तः भवति न भाषापरिवारस्य शतं वर्गे यदि वयं पश्यामः तत्र ईरानी भाषा आगच्छति। मुख्यरूपेण तद् चार्ट् एकवारं पश्यन्तु। भारतीयभाषापरिवार इति एकं विषयः तत्र भवति। भारतीयभाषापरिवारे केषाम् आगमनं भवति। प्रारम्भिकसमये कस्य आगमनम् इत्युक्ते शतं वर्गः केण्टं वर्ग इति एवं प्रकारेण वर्गद्वयं भवति। स्मरणे किञ्चित् स्थापयन्तु। प्रारम्भिकसमये शतं वर्ग, तदुपरान्त केण्टं वर्ग, एवं प्रकारेण तद् वर्गद्वयं भवति। अत्र प्रश्नं करोति शतं वर्गमध्ये कस्य आगमनम् अस्ति इति। सामान्यरूपेण अत्र प्रश्नः किमस्ति, शतं वर्गे कस्य आगमनम् अस्ति इति। शतं वर्गमध्ये अस्माकम् इङ्ग्राजी भाषायाः एव आगमनं भवति एव। अस्तु, क्षणमेकं। भारतीयभाषा मध्ये शतं वर्ग, अपरमेकमस्ति केण्टं वर्ग। केण्टं वर्ग अपि त्रिषु भागेषु विभक्तं भवति। एतत्तु उत्तरं ज्ञातवन्तः ईरानी भाषा इति। क्षणमेकं। हा, एकमस्ति शतं वर्ग, अपरमेकमस्ति केण्टं वर्ग। शतं वर्ग अपि द्विषु भागेषु विभक्तः, एकमस्ति भारतीयशाखा, अपरमेकमस्ति ईरानी शाखा इति। केण्टं वर्ग वास्तविकरूपेण त्रिषु भागेषु व्यक्तम् अस्ति। एकं किमस्ति कैलस्टिक् शाखा, ग्रीक् शाखा, इटालिक् शाखा। कैलस्टिक् शाखा मध्ये भाषाद्वयम् आगच्छति। एका अस्ति का जर्मनी भाषा, इङ्ग्राजी भाषा। इङ्ग्राजी भाषा, जर्मनी भाषा कस्याः शाखायाः अन्तर्भुक्ता इत्युक्ते वर्गः भवति केण्टम्, एतद् भवति केण्टम् इति भवति वर्गः। तदुपरान्त अस्ति का शाखा इत्युक्ते कैलस्टिक् शाखा। कैलस्टिक् शाखा इति तत्र शाखा एका अस्ति एव।
ग्रीक् शाखा कस्मिन् वर्गे आगच्छति इति ग्रीक् शाखा अपि भवति केण्टं वर्गमध्ये एव आगच्छति एव। इरानी शाखा शतं वर्गस्य अन्तर्भुक्ता भवति। इरानी शाखा अपि चतुर्षु भागेषु विभक्ता, एतत् स्मरणे स्थापयन्तु। इरानी शाखा अपि चतुर्षु भागेषु, एका अस्ति का न इरानी क्षम्यताम्, एतद् त्रिषु भागेषु, चतु इति मया उक्तं, त्रिषु भागेषु केचते इत्युक्ते एका अस्ति एव ट्यूनाटिक् शाखा, एका अस्ति प्राचीनफार्सी, अपरमेकमस्ति आधुनिकफार्सी। त्रिषु भागेषु एकमस्ति फार्सी द्वयम् इत्युक्ते एका प्राचीना अपरा एका आधुनिका, पुनश्च ट्यूनाटिक् शाखा। भारतीय भाषावर्गं यदि पश्यामः तत्रापि भाषाद्वयम् अस्ति, इत्युक्ते एकं भवति आर्यभाषा, अपरम् एकं भवति द्राविडभाषा। आर्यभाषा मध्ये आर्यभाषा अपि किं भवति, एकमस्ति आर्यभाषा त्रिषु भागेषु विभक्तः। एका शाखा भवति उत्तरीयः, अपर एका शाखा अस्ति पूर्वीयः, अपर एका शाखा अस्ति पश्चिमीयः। त्रिषु भागेषु उत्तर, पुनश्च अस्ति पश्चिम, पुनश्च अस्ति पूर्व। उत्तरे हिंदी चलति, पश्चिमे भाषाद्वयम्, एका अस्ति गुजराती, अपर एका अस्ति मराठी। पूर्वे भाषा क्षम्यतां भाषात्रयमेव, बंगाली, ओडिया, अहमिया। एकमस्ति बंगाली, अपरमेकमस्ति ओडिया, अपरमेकमस्ति अहमिया। एवं प्रकार तिस्रः भाषा सन्ति। पूर्णं भाषा विषये उक्तवान् इति चिन्तयामि। एकमस्ति केण्टं वर्ग, अपरमेकमस्ति शतं वर्ग। शतं वर्गे भाषाशाखाद्वयम्, एका अस्ति का इत्युक्ते एका भवति अस्माकम् इरानी शाखा, अपरा एका अस्ति भारतीय शाखा। अस्तु, अग्रे गच्छामः। एतस्य विषये एकं स्वतन्त्र वीडियो अस्ति, तद् भवन्तः द्रष्टुम् अर्हन्ति एव। आर्यभाषा मध्ये अन्तर्भुक्ता अस्ति। अत्र आर्यभाषा मध्ये का भाषा अन्तर्भुक्ता अस्ति? तेलुगुभाषा, क्षणमेकं, तेलुगुभाषा, तमिळ्भाषा, ओडियाभाषा, कन्नडभाषा। पश्यामः चेत् अत्र सम्यक् विकल्पः किं भवति? आर्यभाषा मध्ये यदि अत्र का भाषा अन्तर्भुक्ता अस्ति तर्हि सा भाषा भवति ओडियाभाषा इति। अहम् उक्तवान् आर्यभाषा मध्ये किं किं भवति। अस्माकम् आर्यभाषा मुख्यरूपेण त्रिषु भागेषु विभक्ता। एकमस्ति पूर्वीय, उत्तरीय, अपरमेकमस्ति पश्चिमीय। पूर्वभागे भाषात्रयम्, अहमिया, बंगाली, ओडिया, पुनश्च पश्चिमभागे भाषाद्वयं मराठी, पुनश्च गुजराती, उत्तरभागे केवलं हिंदी इति। अग्रे पश्यामः तेलुगु तमिळ् कन्नड मलयालम्, एते चतस्रः भाषा भवन्ति द्राविडभाषा। स्मरणे स्थापयन्तु। क्षणम्। अस्तु, एतत् किमस्ति? तेलुगुभाषा, तमिळ्, पुनश्च कन्नड, एते तिस्रः, पुनश्च मलयालम् इति। एते चतस्रः किं भवन्ति? द्राविड इति। कदाचित् प्रश्नः आगमिष्यति, द्राविडभाषा का इत्युक्ते एतेषु तमिळ्, तेलुगु, कन्नड, पुनश्च मलयालम् इति। अस्तु, परवर्ती प्रश्नं प्रति गच्छामः। अष्टाध्यायीग्रन्थस्य प्रणेता कः? एतेषु कः अष्टाध्यायीग्रन्थस्य प्रणेता भवति? कात्यायन, पाणिनि, पतञ्जलि अथवा नागेशः इति। पश्यामः चेत् अत्र किं भवति? सम्यक् विकल्पः भवति। अष्टाध्यायीग्रन्थस्य प्रणेता कः इत्युक्ते अष्टाध्यायीग्रन्थस्य रचनाकारः भवति पाणिनि इति। वयं तु जानीमः अत्र सम्यक् विकल्पः किं भवति, पाणिनि इति। एवं प्रश्नः कदाचित् भवति, वार्तिककारः कः? कदाचित् एवम् आगच्छति, सूत्रकारः कः इति। सूत्रकारः अपि पाणिनि इति भवति, एतदपि स्मरणे स्थापयन्तु। संस्कृतव्याकरणस्य जनकः कः इति, सः अपि पाणिनि भवति। पुनश्च एवं बहु इत्युक्ते बहवः प्रश्नाः भवन्ति। अष्टाध्यायीग्रन्थस्य प्रणेता कः? पाणिनि। सूत्रकारः कः? पाणिनि। व्याकरणजनकः कः? पाणिनि। एवं प्रकारेण प्रश्नाः भवन्ति एव। कात्यायनं प्रति आगच्छामः। कात्यायनः कः? वार्तिककारः कः इति प्रश्नः आगच्छति। वार्तिककारः कात्यायनः भवति। पुनश्च पतञ्जलि विषये आगच्छति। पतञ्जलि कः? महाभाष्यकारः भवति पतञ्जलि। एतदपि स्मरणे स्थापयन्तु। महाभाष्यकारः पतञ्जलिः, सूत्रकारः पाणिनि, कात्यायनः भवति वार्तिककारः कात्यायनः इति। एवं प्रकारेण अत्र नियमः अस्ति एव। कदाचित् प्रश्नः आगच्छति, एतेषु मुनित्रयेषु कः न आगच्छति? मुनित्रयेषु कः न आगच्छति इत्युक्ते तत्र विकल्पः भवति। मुनित्रयेषु के आगच्छन्ति इत्युक्ते पाणिनि, कात्यायनः, पतञ्जलि इति भवति एव। कदाचित् अपि प्रश्नः आगच्छति, सिद्धान्तकौमुद्याः रचनाकारः कः इति। सिद्धान्तकौमुद्याः रचनाकारः कः अस्ति? भवन्तः कमेण्ट् बाक्स् मध्ये वदन्तु एव। परवर्ती प्रश्नं प्रति गच्छामः एव। एकः गद्यभागः अस्ति। गद्यभागं दृष्ट्वा तस्य उत्तराणि भवन्तः लिखितुम् अर्हन्ति। अहं साक्षात् उत्प्रश्नं प्रति गच्छामि एव। भवन्तः एतद् यदा PDF अहं समूहे प्रेषयामि तदा भवन्तः तत् प्रश्नं द्रष्टुम् अर्हन्ति एव। प्रश्नः अत्र अस्ति, चरन् इत्यत्र किं वदति? चरन् इत्यत्र प्रकृतिप्रत्ययं करोतु इति वदति एव। चरन् इति कथं भवति? चर् प्लस् वतु, अथवा चर् प्लस् ल्यूट्, अथवा चर् प्लस् शत्रु, अथवा चर् लङ् प्रथमपुरुष एकवचने। पश्यामः चेत् चरन् इति अत्र किम् अर्थम् आगच्छति? चर् प्लस् शत्रु इत्युक्ते चरन् इति रूपं सिद्धं भवति। चर् प्लस् शत्रु, अत्र मूलरूपं चरत् इति भवति। अनन्तरं चरन्, पुनश्च चरन्ती, दीर्घैकारस्य आगमनं भवति एव। ल्यूट् प्रत्ययस्य प्रयोगं भवति चेत् किं भवति? चरणम् इति भवति। चर् प्लस् ल्यूट् चरणम्, अथवा चरणं तु न भवति, चरणम् इति तत्र रूपं भवति एव। अतः तदपि स्मरणे स्थापयन्तु। परवर्ती प्रश्नं प्रति गच्छामः। कूशहस्तः, प्रश्नमस्ति, कूशहस्तः अत्र समासः किं भवति? कूशहस्तः समासः किम् अस्ति इति प्रश्नं करोति।
वदामः अत्र कुसहस्तः समासे किं भवति अत्र पश्यामः चेत् समासः अत्र किं भवति कुसहस्तः बहुव्रीहिसमासः कुसहस्तः बहुव्रीहिसमासः इति भवति एतस्य व्यासवाक्यं किमस्ति भवन्तः तत् कामेण्ट् बाक्स् मध्ये वदन्तु एव अस्तु परवर्ती प्रश्नं प्रति गच्छामः सुवर्णकङ्कणम् इति का विभक्ति सुवर्णकङ्कणं का विभक्ति कर्तरि प्रथमा कर्मणि द्वितीया अथवा उक्ते कर्मणि प्रथमा अथवा दानार्थे चतुर्थी अत्र पश्यामः चेत् ऊर्ध्वम् अनुच्छेदं भवन्तः पश्यन्तु उत्तरं भवन्तः स्वयमेव प्राप्स्यन्ति अतः सुवर्णकङ्कणम् उत्तरे उक्ते कर्मणि प्रथमा इति भवति विषसंसर्गः विषेण संसर्गः विषाय संसर्गः विषसंसर्गः विषस्य संसर्गः अनुच्छेदं यद् भवन्तः पश्यन्ति तदा एव एतस्य उत्तरं भवन्तः सम्यक् रूपेण ज्ञातुम् अर्हन्ति अतः एकवारम् अनुच्छेदमेव पश्यन्तु विषसंसर्गः इति कुत्र आगच्छति वास्तविकरूपेण एतद् अनुच्छेदं यदा अहं पश्यामि एतत् अनुच्छेदः तु एषः अनुच्छेदः कुत्र उपलब्धः इत्युक्ते अस्माकं मूलरूपेण हितोपदेशे एव उपलब्धः अस्ति एव विषसंसर्गः इति तु मया न लब्धम् एतावत्पर्यन्तम् अविष्टाः अत्र अस्ति विषसंसर्गो अमृतो अपि अस्तु एतत् किञ्चित् न ज्ञायते किम् अत्र सम्यक् इति एकवारम् अनुच्छेदं पश्यामः चेत् तत्र सम्यक् उत्तरं वयं वक्तुं शक्नुमः भद्राणि भद्राणि अत्र सम्यक् विकल्पः किं भवति सुखानि सन्तोषं समृद्धिः अथवा कल्याणानि भद्राणि एतस्य सम्यक् उत्तरं किम् इति वदामः एकवारं भद्राणि इति शब्दस्य अर्थं भवति कल्याणानि कल्याणानि वचनानि वदति इति परवर्ती प्रश्नं प्रति गच्छामः नीत्वा अत्र नीत्वा मध्ये प्रकृतिप्रत्ययः किं भवति नीत्वा अत्र प्रकृतिप्रत्ययं पश्यामः चेत् नी प्लस् त्वा नीत्वा इति रूपं शुद्धं भवति नी प्लस् त्वा नीत्वा परवर्ती प्रश्नं प्रति गच्छामः अन्यत्रापि पश्यन्तु नीत्वा अत्र शत्रुप्रत्ययस्य प्रयोगः भवति किं भवति नीत्वा मध्ये किं भवति मूलरूपेण अत्र कदाचित् नयन् नयन् अथवा नयन्ती दीर्घैकार मूलरूपं नयत् इत्यत्र भवति त्वा प्रत्ययः तु नीत्वा इति अभवत् एव अन्यत्र तु नास्ति एव अस्तु परवर्ती प्रश्नं प्रति गच्छामः प्रथमदिवसे अयं प्रसङ्गः कुतः आगच्छति अयं प्रसङ्गः आगच्छति मेघदूततः एव प्रथमदिवसे अत्र समासः किं भवति इति प्रश्नं करोति प्रथमदिवसे सम्यक् कर्मधारयसमासः उत्तमं परिणतगजः इति शब्दस्य को अर्थः इति क्रीडारतः वृद्धः कृतति मद अनन्तप्रहारः अथवा मदवारितपरिप्लूतः पदमात्र सम्यक् रूपं किं भवति उत्तरमपि किम् अस्ति परिणतगजः इति शब्दस्य को अर्थः इति अयं प्रसङ्गः भवन्तः एतस्य सम्यक् उत्तरं प्राप्तुं भवन्तः मेघदूतस्य एव मन्ये द्वितीय अथवा तृतीयश्लोके एषः प्रसङ्गः वर्तते एव तृतीयश्लोके अथवा तृतीयश्लोके प्रायः अस्ति एव अबला इति शब्दस्य को अर्थः अबला इति शब्दस्य अर्थं पश्यामः चेत् अबला शब्दस्य अर्थं भवति दुर्बला इति शक्यते एव मेघदूततः एव गृहीतमस्ति एव प्रकोष्ठशब्दस्य कः अर्थः गृहं श्रेणीगृहं मणिबन्धः अथवा बाहु पश्यामः चेत् एषः श्लोकः अपि कुतः गृहीतः अस्ति एषः श्लोकः अपि तस्य हितोपदेशतः एव गृहीतं भवति क्षम्यतां मेघदूततः एव प्रश्नः एव आगच्छति श्लोकमस्ति तस्मिन् द्रौ कतिचिदबलाभिः प्रयुक्तः शकामि प्रमुखरूपेण इति श्लोकं पश्यामः एव मन्दाक्रान्त छन्दसि विरचितमस्ति मेघदूतस्य श्लोकः अस्ति कनकवलया तौ अत्र मूलरूपेण पश्यामः चेत् एव मणिबन्धः इति अत्र सम्यक् उत्तरं भवति एव अस्तु परवर्ती प्रश्नं प्रति गच्छामः अभिनयमाध्यमेन प्रयुज्यते अभिनयमाध्यमेन कस्य शिक्षणं भवति इति प्रश्नं करोति अभिनयमाध्यमेन प्रयुज्यते उद्बोधनविधि अथवा प्रवचनविधि व्युत्पत्तिविधि अथवा तुलनाविधि अभिनयमाध्यमेन कस्य प्रयोगः भवति पश्यामः चेत् तत्र सम्यक् विकल्पः किं भवति अभिनयमाध्यमेन प्रमुखरूपेण उद्बोधनविधे एव प्रयोगः भवति अभिनयमाध्यमेन उद्बोधनविधे एव कश्चन अंशः भवति अभिनयः इति प्रमुखरूपेण पश्यन्तु छात्राणां काठिन्यनिवारणार्थं किं भवति विधित्रयं भवति एकमस्ति किम् उद्बोधनविधि काठिन्यनिवारणानिमित्तमेव एते पद्धतित्रयम् उद्बोधन प्रवचन व्युत्पत्ति उद्बोधनविधिमध्ये के आगताः भवन्ति उद्बोधनविधिमध्ये अभिनयं किञ्चित् स्मरण लिखन्तु अभिनयं पुनश्च चित्रविधि प्रतिकृतिविधि इत्युक्ते मोडेल् प्रतिकृति इत्युक्ते मोडेल् भवति पुनश्च क्रियाप्रदर्शनम् एते तत्र आगच्छन्ति प्रवचनविधिमध्ये के आगच्छन्ति अनुवादकार्यः शब्दकोशकार्यः परिभाषा टीका एते सर्वे आगच्छन्ति प्रवचनविधिमध्ये व्युत्पत्तिमध्ये के आगच्छन्ति व्युत्पत्तिमध्ये उपसर्गः प्रकृतिप्रत्ययः सन्धिः समासः तुलना पर्याय विलोम वाक्य सारांश प्रसंग उदाहरण व्याख्या एते सर्वे आगच्छन्ति व्युत्पत्तिमध्ये एव पुनरेकवारं स्मरणे स्थापयन्तु छात्राणां काठिन्यनिवारणनिमित्तं पद्धतित्रयम् अस्ति उद्बोधन प्रवचन व्युत्पत्ति इति उद्बोधनमध्ये चतस्रः अंशाः सन्ति अभिनयः चित्रः
प्रतिलिपि पुनश्च क्रियाप्रदर्शनम् इति। प्रवचनमध्ये अपि तथैव आगच्छति। प्रारम्भिकसमये के सन्ति इत्युक्ते अनुवादः, शब्दकोशः, पुनश्च परिभाषा, पुनश्च टीका प्रवचनमध्ये आगच्छन्ति। व्युत्पत्तिमध्ये व्याकरणसम्पर्कीयाः ये सन्ति इत्युक्ते उपसर्गः, प्रस्तुति, उपसर्गः, प्रकृतिप्रत्ययः, सन्धि, समासः, तुलना, एते सर्वे तत्रैव आगच्छन्ति। एषा तुलनाविधिः अपि व्युत्पत्तिविधेः कश्चन अंशः अस्ति एव। अस्तु, अग्रे गच्छामः। दृश्यकाव्ये अन्तर्भुक्तं। दृश्यकाव्ये एतेषु कः भवति? नाटकं, महाकाव्यं, कथाकाव्यम् अथवा चम्पूकाव्यं। दृश्यकाव्ये कः अन्तर्भुक्तं भवति? नाटकं, महाकाव्यं, कथाकाव्यम् अथवा चम्पूकाव्यं। पश्यामः चेत् दृश्यकाव्यं कः भवति? दृश्यकाव्यं भवति नाटकम् इति। काव्यसम्पर्के कश्चन प्रश्नः भवति एव, काव्यं कतिविधम् इति प्रश्नम् आगतं गतसत्रे। द्विविधम् इति ये स्थापितवन्तः तेषां कृते अपि अङ्कः आसीत्, ये त्रिविधम् इति स्थापितवन्तः तेषां कृते अपि अङ्कः आसीत् एव। काव्यं प्रमुखरूपेण पश्यामः चेत् द्विविधमेव भवति। वास्तविकरूपेण सत्यरूपेण काव्यं द्विविधमस्ति। किं च गेचते? एकमस्ति किं न दृश्यकाव्यम्, अपरमेकमस्ति श्रव्यकाव्यम् इति। दृश्यकाव्ये के भवन्ति इत्युक्ते नाटकं भवति, रूपकं भवति, प्रकरणं भवति, एते सर्वे दृश्यकाव्ये आगच्छन्ति। श्रव्यकाव्ये के सन्ति? श्रव्यकाव्ये अस्माकं गद्य पद्य चम्पू एवं प्रकरणं तत्र त्रिविधं भवति एव श्रव्यकाव्ये अस्माकम्। एतद् अत्र अस्ति महाकाव्यम् इति। महाकाव्यमपि स्मरणे स्थापयन्तु। एकवारं प्रश्नः आसीत्, महाकाव्यं केन बद्धं? महाकाव्यं सर्गबद्धम् अपि सम्यक् अस्ति। यतोहि तत्र किं भवति, यद् अस्माकं महाकाव्यं अस्माकं किम् आसीत्, श्रुतिबद्धम् अपि भवति। उभयम् अपि उत्तरं शुद्धं भवति। तद् यदा आगच्छति तस्मिन् समये तस्य व्याख्यानं कुर्मः, चर्चां कुर्मः। महाकाव्यम् इत्युक्ते रामायणमहाभारत आधारितमेव प्रश्नं तत् आसीत्। तद् यतोहि ते सर्वे अपि महाकाव्यानि आसन्। सर्गबद्धम् आसीत्। अस्तु, काव्यं द्विविधमस्ति, एकमस्ति दृश्यम्, अपरमेकं श्रव्यं। श्रव्यमपि त्रिविधम्, एकमस्ति गद्य पद्य चम्पू इति। अग्रे इतोपि पश्यन्तु, कथा अपि द्विविधा भवति। एका अस्ति कथा, क्षम्यतां, गद्यमपि द्विविधमस्ति। एकमस्ति कथाकाव्य, कथा अपर एका अस्ति आख्यायिका। पद्यमपि त्रिविधमस्ति। एकमस्ति किं महाकाव्यं, अनन्तरं खण्डकाव्यं, किञ्चित् द्विविधं स्यात् कदाचित्, कदाचित् स्मरणे न भवति। महाकाव्यं पुनश्च खण्डकाव्यं, अनन्तरं चम्पू तु स्वतन्त्रमस्ति एव। अस्तु, परवर्ती प्रश्नं प्रति गच्छामः। चाणक्यस्य सौभाग्यचिह्नं परिलक्षितं। चाणक्यस्य सौभाग्यचिह्नं कुत्र आसीत् इति प्रश्नं करोति। दक्षिणहस्ते, दक्षिणपादे, सम्मुखदन्ते, गुल्फुके। पश्यामः चेत् तत्र सम्यक् विकल्पः भवति। तस्य चाणक्यस्य सौभाग्यचिह्नम् आसीत् सम्मुखदन्ते एव आसीत्। तस्य सम्मुखदन्ते एव चाणक्यस्य सौभाग्यचिह्नम् आसीत् एव। परवर्ती प्रश्नः अस्ति, पश्यतु क्षणम् एकं पुनश्च। हा, बानरकथानुसारं बानरः अवसत्। बानरकथां यदि वयं पश्यामः, बानरः कुत्र अवसत् इति? आम्रवृक्षे, जम्बूवृक्षे, समीवृक्षे अथवा बट्टवृक्षे? चाणक्य, क्षम्यतां, बानरकथानुसारं बानरस्य निवासस्थानम् आसीत् जम्बूवृक्षे इति। तत् सम्यक् विकल्पः अत्र किं भवति? जम्बूवृक्षे इति। परवर्ती प्रश्नः अस्ति, पश्यन्तु। सामान्यश्रवणस्य विभागे अन्तर्भुक्तं। सामान्यश्रवणस्य विभागे एतेषु कः अन्तर्भुक्तं भवति? एकाग्रश्रवणं, सन्दर्भवाक्यश्रवणं, समस्यामूलकं श्रवणम् अथवा व्याकरणरूपश्रवणम्। पश्यामः चेत् तत्र सम्यक् विकल्पः किं भवति? सामान्यश्रवणस्य कश्चन विभागः भवति चेत् तत्र श्रवणं प्रमुखरूपेण पश्यामः। क्षणं श्रवणम् अस्माकं द्विविधं भवति। स्मरणे स्थापयन्तु। श्रवणम् अस्माकं किम् अस्ति? द्विभागेषु व्यक्तं भवति। एकं किम् अस्ति? सामान्यश्रवणम्। अपरमेकं किम् अस्ति? चयनात्मकश्रवणं। सामान्यश्रवणे अपि पञ्चभागेषु व्यक्तं भवति। तेषु एकः भागः किम् अस्ति? एकाग्रश्रवणम् इति। एतत् स्मरणे स्थापयन्तु। कदाचित् परीक्षासु प्रश्नः अपि आगमिष्यति श्रवणसन्दर्भे एव। अतः श्रवणम् अस्माकं किं भवति? द्विभागेषु विभक्तं भवति। एकमस्ति सामान्यश्रवणम्, अपरमेकमस्ति चयनात्मकश्रवणम् इति। तत्र सामान्यश्रवणे प्रमुखरूपेण के सन्ति? सामान्यश्रवणे पञ्चभागेषु विभक्तं भवति। एकमस्ति पर्याप्त, सन्तचितः, एकाग्र, अनौपचारिक, बाधाहीन। स्मरणे स्थापयन्तु। पर्याप्त, सन्तचित, एकाग्र, अनौपचारिक, बाधाहीन। तेषां विषये विस्तृतरूपेण अग्रे चर्चां कर्तुं शक्नुमः। इदानीं समय अभावः भवति। परवर्ती समये समस्यामूलकश्रवणे के सन्ति? नूतनशब्दग्रहण, संरचनात्मकपदग्रहण, समस्यामूलकः, व्याकरणरूपः, पुनश्च सन्दर्भवाक्यः। इत्युक्ते अत्र ये त्रयः सन्ति, यथा सन्दर्भवाक्यश्रवणं, समस्यामूलकं श्रवणम् अथवा व्याकरणरूपप्रश्नः, एते सर्वे भवन्ति चयनात्मकश्रवणस्य अन्तर्भुक्ताः इति। सामान्यश्रवणस्य अन्तर्भुक्तः कः अस्ति इत्युक्ते एकाग्रश्रवणं भवति। मनुष्यस्य वाणी यदा प्रकटिता भवति सा कीदृशी वाणी भवति? अस्माकम् एतद् वक्तुं शक्नुमः भाषणकौशलसन्दर्भात्। श्रवणकौशलात् एकः प्रश्नः भवति, इदानीं भाषणकौशलात् अस्ति। मनुष्यस्य वाणी यदा प्रकटिता भवति तदा सा वाणी किं भवति? न, एतत्तु वयं जानीमः एव। मनुष्यस्य वाणी यदा प्रकटिता भवति तस्मिन् समये सा वाणी वैखरी इति रूपेण प्रकाशितं भवति एव।
परवाणी का परवाणी भवति ब्रह्मस्वरूपा परवाणी अस्माकं ब्रह्मस्वरूपा भवति पश्यन्ति का भवति पश्यन्ति भवति प्रकाशमाना मध्यमा भवति अन्तसङ्कल्परूपा अतः वैखरीवाणी अस्माकं भवति प्रकटिरूपा इति अतः स्मरणे स्थापयन्तु प्रकटिरूपा का वाणी अस्ति प्रकटिरूपा भवति अस्माकं वैखरी इति परवर्ती समये पश्यामः अर्थम् अज्ञात्वा पठनम् अर्थं न ज्ञात्वा पठनं कीदृशपठनस्य अन्तर्भुक्तं भवति अर्थं न ज्ञात्वा पठनम् अस्माकं भवति मन्दपठनम् इति तत् स्मरणे स्थापयन्तु मन्दपठनं भवति अस्माकं अर्थम् अज्ञात्वा पठनम् इति इत्युक्ते पठनस्य गतिविषये अत्र भवति द्रुतपठनं मन्दपठनं लयपठनम् इति पठनस्य गतिः एवम् अस्ति एव अस्तु अग्रे परवर्ती प्रश्नं प्रति गच्छामः अख्य क्षणमेकं अक्षरस्य अनुकरणेन विहितः लेखः अक्षरस्य अनुकरणं कृत्वा यद् लेखनं चलति सः लेखः कीदृशलेखः अस्ति अनुलेखः प्रतिलेखः श्रुतलेखः अथवा रचनालेखः इति वदामः अत्र सम्यक् विकल्पः किम् अस्ति अक्षरस्य अनुकरणं कृत्वा लेखनम् अतः तत् सम्यक् विकल्पः भवति अनुलेखः इति अतः सम्यक् विकल्पः किं भवति अनुलेखः इति एते सम्भवन्तः आङ्ग्लनाम अपि स्मरणे स्थापयन्तु अनुलेखः इत्युक्ते ट्रान्स्क्रिप्शन् प्रतिलेखः इत्युक्ते पाराग्राफ् इति भवति श्रुतलेख इत्युक्ते डिक्टेशन् भवति रचनालेख इत्युक्ते तद् पाराग्राफ् एव लेखनम् इति भवति अतः एतेषाम् आङ्ग्लनामपि भवन्तः स्मरणे स्थापयन्तु परवर्ती प्रश्नः अस्ति प्रबन्धलेखः क्रियते प्रबन्धलेखः कुत्र चलति प्रबन्धलेखः यदि पश्यामः चेत् श्रुतलेखविधिना प्रतिलेखविधिना अनुलेखविधिना अथवा रचनालेखविधिना पश्यामः चेत् अस्माकं रचनालेखविधिना एव अस्माकं किं प्रबन्धलेखः भवति एतत् अत्यन्तम् इम्पोर्टेण्ट् अस्ति तत् स्मरणे स्थापयन्तु प्रबन्धलेखः कुत्र चलति इत्युक्ते रचनालेखविधिना एव चलति एव मुख्यरूपेण रचनालेखविधिः पश्यामः चेत् एतत् द्विविधं भवति एकमस्ति मौखिकम् अपरमेकमस्ति लिखितं तदनन्तरमपि मौखिकमपि चतुर्षु भागेषु व्यक्तं भवति अतः तद्विषये अपि चर्चां न कुर्मः रचनालेखः अपि कति भागेषु इत्युक्ते तदस्माकं किं भवति द्विषु भागेषु व्यक्तं भवति परवर्ती प्रश्नः अस्ति गुरु आदौ नियमपूर्वकं पाठ गुरु प्रारम्भिकसमये नियमपूर्वकं पठति चेत् तद् किं भवति गुरु आदौ नियमपूर्वकपाठः तद् भवति आदर्शवाचनम् तत् किमिति उच्यते आदर्शवाचनम् इति उच्यते एतदपि कस्मिन् सोपाने आगच्छति एतदपि अस्माकम् आगच्छति उपस्थापनासोपाने एव आगच्छति प्रत्यक्षपद्धत्याः कश्चन